महोदय, मित्राणश्च सर्वेभ्यः नमस्कारः। अद्य अस्माकं देशस्य भारतस्य स्वतन्त्रदिनोत्सवः अस्ति। सर्वेभ्यः स्वतन्त्रदिनोत्सवः शुभाशयः। अहम् अच्युतगौडः भारतस्य महत्त्वस्य विषये वदामि। उत्तरं यत् समुद्रस्य हिमाद्रश्चैव दक्षिणं तत्पृष्ठं भारतं नाम भारतीयत्र सन्ततिः। The land which is spread to the north of the ocean and south of the Himalaya is known to be Bharata. अतः अस्माकं देशस्य विकसितः भवतु, सुसम्पन्नः भवतु, समर्थः भवतु इति अस्माकम् आशा भवतु। शक्तिसंवृतं युक्तिसंवृतं शक्तियुक्तिसंवृतं भवतु भारतं। भारतं भारतं भवतु भारतम्। भारतस्य ध्वजः त्रिवर्णः अस्ति। तत्र केसरवर्णः त्यागस्य शौर्यस्य संकेतः, श्वेतवर्णः शान्ति संकेतः, हरितवर्णः समृद्धि संकेतः, चक्रं कर्तव्यं धर्मं च बोधयति। वयं राष्ट्रध्वजः नमामः। जयतु भारतं, जयतु संस्कृतं, वन्दे मातरं। जय हिंद।